Om Jai Sri Mahagam Ganapatiye Namaha. Om Namah Shivaya. Today we will try to hear the slokas from Lord Sri Sivasasra Parayanam Falasruti, slokas from 11 to 15 and learn them. The text of these slokas are given in the description below. ఇవాళ మనము శ్రీ శివసహస్ర పారాయణంలోని ఫలశ్రుతి శ్లోకములు 11 నుండి 15 వరకు విని నేర్చుకుందాము. ఈ శ్లోకముల యొక్క టెక్స్ట్ కింద డిస్క్రిప్షన్ భాగములో ఇవ్వబడినది. जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्नो निश्चला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रसन्नवत्सलो देवः संसारात्तान् समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम्. ओम नमः शिवाय.